శ్రీ షణ్ముఖ స్తోత్రం. नारदादिदेवयोगिवृन्दहृन्निकेतनं बर्हिवर्यवाहमिन्दुशेखरेष्टनन्दनं भक्तलोकरोगदुःखपापसङ्गभञ्जनं भावयामि सिन्धुतीरवासिनं षडाननम् तारकारिमिन्द्रमुख्यदेववृन्दवन्दितं चन्द्रचन्दनादिशीतलाङ्कमात्मभावितं यक्षसिद्धकिन्नरादिमुख्यदिव्यपूजितं भावयामि सिन्धुतीरवासिनं षडाननम् चम्पकाब्जमालतीसुमादिमाल्यभूषितं दिव्यषट्किरीटहरकुण्डलाद्यलङ्कृतं कुङ्कुमादियुक्तदिव्यगन्धपङ्कलेपितं भावयामि सिन्धुतीरवासिनं षडाननम् आश्रिताखिलेष्टलोकरक्षणमराङ्घ्रिपं शक्तिपाणिमुच्यतेन्द्रपद्मसम्भवाधिपं शिष्टलोकचिन्तितार्थसिद्धिदानलोलुपं भावयामि सिन्धुतीरवासिनं षडाननम् वीरबाहुपूर्वकोटिवीरसङ्गसौख्यदं शूरपद्ममुख्यलक्षकोटिशूरमुक्तिदम् इन्द्रपूर्वदेवसङ्गसिद्धनित्यसौख्यदं भावयामि सिन्धुतीरवासिनं षडाननम् जम्बवैरिकामिनी मनोरथाभिपूरकं कुम्भसम्भवाय सर्वधर्मसारदायकम् तम्भवाब्धिपोतमम्बिकेयमाशु सिद्धितं भावयामि सिन्धुतीरवासिनं षडाननम् पूर्णचन्द्रबिम्बकोटितुल्यवक्त्रपङ्कजं वर्णनीयसच्चरित्रमिष्टसिद्धिदायकम् स्वर्णवर्णगात्रमुग्रसिद्धलोकशिक्षकं भावयामि सिन्धुतीरवासिनं षडाननम् पूर्वजन्मसञ्चितागसङ्गभङ्गतत्परं सर्वधर्मदानकर्मपूर्वपुण्यसिद्धिदम् सर्वशत्रुसङ्गभङ्गदक्षमिन्द्रजापतिं भावयामि सिन्धुतीरवासिनं षडाननम् इति श्रीमच्छङ्करा भगवतः कृतोतिरुचेन्दुर् శ్రీషణ్ముఖస్తోత్రం సంపూర్ణం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.